CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकम्। तृतीयः पाठः पृष्ठसङ्ख्या 29। मित्राय नमः। पृष्ठस्य दक्षिणभागे एकं QR कोड् अस्ति। अत्र पाठसम्बद्धान् अन्यान् सन्दर्भसामग्रीन् प्राप्नुमः। अत्र पृष्ठे कानिचन चित्राणि सन्ति। प्रथमे चित्रे द्वे बालिके स्तः परस्परं वार्तालापं कुरुतः। प्रथमा वदति, अहो योगिते, त्वं प्रातः किं करोषि? सा वदति, अहं प्रतिदिनं प्रातः पित्रा सह उद्यानं गच्छामि। उद्याने किं करोषि भो? तर्हि सा वदति, अहं तु भ्रमणं करोमि, किन्तु बहवः जनाः तत्र व्यायामं योगासनानि च कुर्वन्ति। तृतीये चित्रे काश्चन बालिकाः प्रसन्नवदनाः परस्परं वार्तालापं कुर्वन्ति। अहो योगासनानि वयमपि ज्ञातुमिच्छामः। तर्हि वयं सर्वे योगशिक्षिकायाः समीपं गच्छामः। सर्वे उत्साहेन योगशिक्षिकायाः समीपं गच्छन्ति। पृष्ठसङ्ख्या 30। प्रातःकाले सूर्यः उदेति। अत्र पृष्ठे काश्चन योगमुद्राः सन्ति। प्रथमां योगमुद्रायाम् एका बालिका सूर्यं नमस्करोति। ॐ मित्राय नमः। द्वितीये चित्रे एका बालिका शिरम् उपरि कृत्वा हस्तौ च आकाशे ऊर्ध्वं प्रसार्य उपरि पश्यति। ॐ रवये नमः। तृतीयमुद्रायां बालिका इदानीम् अधोभागे शिरसम् अधो कृत्वा हस्ताभ्यां च भूमिं स्पर्श्य स्वजानुं पश्यति। कटिभागः उपरि अस्ति। ॐ सूर्याय नमः। चतुर्थमुद्रायां बालिका स्वदक्षिणपदं प्रसार्य वामपदम् अग्रे कृत्वा जानुतः अर्धवर्तनं कृत्वा करतलद्वयेन च पृथिवीं स्पर्श्य सम्मुखं पश्यति। ॐ भानवे नमः। पञ्चममुद्रायां बालिका पादाभ्यां प्रसार्य पादयोः पृष्ठभागतः अङ्गुलिभ्यां पृथिवीं स्पर्शति। अग्रे करतलद्वयं च पृथ्वीं क्षिपति। स्वसम्पूर्णं शरीरम् उत्थापयति। कटिभागः ऊर्ध्वमस्ति। बालिका पृथ्वीं च पश्यति। ॐ खगाय नमः। अग्रिमायां मुद्रायां बालिका जानुना पृथ्वीं स्पर्शति। हस्तौ कूर्चिकायाः समीपं वर्तयति। कटिभागं किञ्चित् ऊर्ध्वम् उत्थापयति। जानुभ्यां पृथ्वीं स्पर्शति। पादाङ्गुल्यः च पृथ्वीं स्पर्शन्ति। पार्ष्णिद्वयं च ऊर्ध्वम् अस्ति। ॐ पूषणे नमः। सप्तममुद्रायां बालिका उदरं जानुभ्यां च ऊर्ध्वम् उत्थापयति। हस्ताभ्यां पृथ्वीं स्पर्शति। मुखम् ऊर्ध्वं कृत्वा सम्मुखं पश्यति। ॐ हिरण्यगर्भाय नमः। अग्रिमायां मुद्रायां बालिका स्वपादाभ्यां मस्तकेन च पृथ्वीं स्पर्शति। स्वकटिभागं पूर्णरूपेण ऊर्ध्वं कृत्वा V इति आकारं दर्शयति। हस्तौ च शिरसः उपरि पृथ्वीं स्पर्शति। अग्रिमायां मुद्रायां बालिका स्ववामपादम् अर्धं वर्तयति। हस्तौ पृथ्वीं निक्षिपति। दक्षिणपादं पूर्णं प्रसार्य चिबुकम् उपरि कृत्वा सम्मुखं पश्यति। यथा क्रियासङ्ख्या 4 मध्ये प्राप्नुमः।
अग्रिमायां मुद्रायां बालिका पुनः क्रियासङ्ख्या 3 वत् स्थिता भूत्वा कटेः अधभागे शिरसा वर्तयति, कटिभागम् उपरि वर्तते, हस्तौ पादाभ्यां च पृथ्वीं स्पर्शति, शिरः च निच्चैः अस्ति। ॐ मरीचये नमः। अग्रिमायां मुद्रायां बालिका स्वपादम् अर्धं वर्तयति, हस्तौ पृथ्वीं निक्षिपति, दक्षिणपादं पूर्णं प्रसार्य चिबुकम् उपरि कृत्वा सम्मुखं पश्यति, यथा क्रियासङ्ख्या 4 मध्ये प्राप्नुमः। ॐ आदित्याय नमः। अग्रिमायां मुद्रायां बालिका पुनः क्रियासङ्ख्या 3 वत् स्थिता भूत्वा कटेः अधभागे शिरसा वर्तयति, कटिभागम् उपरि वर्तते, हस्तौ पादाभ्यां च पृथ्वीं स्पर्शति, शिरः च नीचैः अस्ति। ॐ सवित्रे नमः। अग्रिमायां मुद्रायां छात्रा क्रियासङ्ख्या 2 वत् उभौ हस्तौ आकाशे प्रसार्य मुखम् उपरि कृत्वा आकाशं पश्यति। ॐ अर्काय नमः। अन्तिमायां मुद्रायां बालिका क्रियासङ्ख्या 1 वत् पुनः स्थिता भूत्वा सूर्यं नमति। ॐ भास्कराय नमः। सर्वान्ते ॐ सवित्रे सूर्यनारायणाय नमः। अग्रे शिक्षिका अपि नमस्करोति। पृष्ठसङ्ख्या 30। छात्रा नमो नमः आचार्ये। आचार्या वदति शुभं भवतु, उपविशन्तु सर्वे। छात्राः आचार्ये, किम् अद्य भवान् अस्मान् योगासनं शिक्षयति? आचार्या निश्चयेन, वदन्तु किम् आसनं शिक्षितुम् इच्छन्ति? योगिता आचार्ये, अद्य सूर्यनमस्कारं शिक्षयतु। आचार्या समीचीनं। सूर्यनमस्कारः 12 आसनानां समाहारः अस्ति। प्रत्येकस्मात् सूर्यनमस्कारात् पूर्वम् एकः मन्त्रः भवति। तेषु प्रथमः मन्त्रः अस्ति ॐ मित्राय नमः इति। छात्राः आं महोदये, वयं स्मरामः। पृष्ठसङ्ख्या 31। आचार्या अत्युत्तमं, मिलित्वा वदन्तु। छात्राः ॐ मित्राय नमः, ॐ रवये नमः, ॐ सूर्याय नमः, ॐ भानवे नमः, ॐ खगाय नमः, ॐ पूष्णे नमः, ॐ हिरण्यगर्भाय नमः, ॐ मरीचये नमः, ॐ आदित्याय नमः, ॐ सवित्रे नमः, ॐ अर्काय नमः, ॐ भास्कराय नमः। सर्वान्ते ॐ सवित्रे सूर्यनारायणाय नमः। आचार्या अत्युत्तमम्। इदानीम् एकेन श्लोकेन सूर्यनमस्कारस्य बहूनि प्रयोजनानि वदामि। भवन्तः शृण्वन्तु, अनुवदन्तु च। आदित्यस्य नमस्कारान् ये कुर्वन्ति दिने दिने, आयुः प्रज्ञा बलं वीर्यं तेजस्तेषां च जायते। एवं योगासनेषु सूर्यनमस्कारः एकः श्रेष्ठः आसनक्रमः अस्ति। सूर्यनमस्कारेण शारीरिकं, मानसिकम्, आध्यात्मिकं च बलं वर्धते। अतः वयं प्रतिदिनं सूर्यनमस्कारं कर्वाम। स्वस्थं शरीरं, स्वस्थं मनः च प्राप्नुवाम। अस्तु, पुनः अग्रिमकक्षायाम् अन्येषाम् आसनानां विषये ज्ञास्यामः। छात्राः धन्यवादाः आचार्ये। पृष्ठसङ्ख्या 32। वयं शब्दार्थान् जानीमः। शब्दः अर्थः हिन्दी, इंग्लिश मातृभाषया अर्थं लिखन्तु, अनुवदन्तु, पश्चात् उच्चारणं कुर्वन्तु, दोहराएं, रिपीट। अग्रिम कक्षायाम्, आगामिनी वर्गे, अगली कक्षा में, इन द नेक्स्ट क्लास, प्रज्ञा, मेधा, बुद्धि, इंटेलिजेंस,
अथवा विजडम, वीर्यम पराक्रमः, वीरता वेगर, तेजः दीप्तिः, कान्तिः ब्रिलियंस, आध्यात्मिकम आध्यात्म विषयकम आध्यात्मिक स्पिरिचुअल, स्वस्थम निरोगम स्वस्थ हेल्दी, मित्रः खगः पूषा रविः भानुः हिरण्यगर्भः मरीचिः सविता अर्कः भास्करः सूर्यः सूरज सन। मातृभाषया अर्थं लिखन्तु। अत्र रिक्तस्थानानि वर्तन्ते। स्वस्वमातृभाषया शब्दानाम् अर्थम् आत्मना लिखन्तु। वयम् अभ्यासं कुर्मः। प्रश्नसङ्ख्या 1। अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। क शुभं भवतु इति कः वदति? अग्रे रिक्तस्थानं। ख योगिता आचार्यां किं शिक्षयतु इति वदति। रिक्तस्थानं। ग सूर्यनमस्कारः कतीनाम् आसनानां समाहारः अस्ति। रिक्तस्थानं। घ केषु सूर्यनमस्कारः श्रेष्ठः। रिक्तस्थानं। ङ सूर्यनमस्कारेण जनाः कीदृशं शरीरं प्राप्नुवन्ति। रिक्तस्थानं। प्रश्नसङ्ख्या 2। अधोलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखन्तु। क सर्वे छात्राः आचार्यां किं पृच्छन्ति। अधोभागे रिक्तस्थानं। ख सूर्यनमस्कारः इत्यनेन कः आशयः। अधोभागे रिक्तस्थानं। ग आचार्याः कं श्लोकं पाठयति। अधोभागे रिक्तस्थानं। घ सूर्यनमस्कारस्य प्रथमः मन्त्रः कः। अधोभागे रिक्तस्थानं। ङ सूर्यनमस्कारेण कीदृशं बलं वर्धते। अधोभागे रिक्तस्थानं। रिक्तस्थानेषु उत्तराणि लिखन्तु। पृष्ठसङ्ख्या 33। प्रश्नसङ्ख्या 3। पाठात् समुचितं पदं चित्वा अधः रिक्तस्थानानि पूरयन्तु। क प्रत्येकस्मात् रिक्तस्थानं पूर्वम् एकः मन्त्रः भवति। ख वयं प्रतिदिनं रिक्तस्थानं करवाम। ग स्वस्थं रिक्तस्थानं स्वस्थं रिक्तस्थानं च प्राप्नुवाम। घ एकेन रिक्तस्थानं सूर्यनमस्कारस्य बहूनि प्रयोजनानि वदामि। ङ आदित्यस्य रिक्तस्थानं ये कुर्वन्ति दिने दिने। रिक्तस्थानेषु उत्तराणि लिखन्तु। अधोलिखितानि शब्दरूपाणि पठन्तु अवगच्छन्तु च। लिङ्गं शब्दः चतुर्थी विभक्तिरूपाणि एकवचनं द्विवचनं बहुवचनम्। अकारान्त पुल्लिङ्गं छात्र छात्राय छात्राभ्यां छात्रेभ्यः। नायक नायकाय नायकाभ्यां नायकेभ्यः। आदित्य आदित्याय आदित्याभ्याम् आदित्येभ्यः। आकारान्त स्त्रीलिङ्गम् आचार्या आचार्यायै आचार्याभ्याम् आचार्याभ्यः। योगिता योगितायै योगिताभ्यां योगिताभ्यः। बालिका बालिकायै बालिकाभ्यां बालिकाभ्यः। ईकारान्त स्त्रीलिङ्गं शालिनी शालिन्यै शालिनीभ्यां शालिनीभ्यः। नदी नद्यै नदीभ्यां नदीभ्यः। भगिनी भगिन्यै भगिनीभ्यां भगिनीभ्यः। अकारान्त नपुंसकलिङ्गम् आसन आसनाय आसनाभ्याम् आसनेभ्यः। भोजन भोजनाय भोजनाभ्यां भोजनेभ्यः। फल फलाय फलाभ्यां फलेभ्यः। पृष्ठसङ्ख्या 34। अत्र इदम् अवधेयम्। नमः शब्दस्य योगे चतुर्थी विभक्तिः भवति। यथा भास्कराय नमः। अत्र पृष्ठे एकं चित्रमस्ति। चित्रे समुद्रतटः वर्तते। तटस्थाने अनेके वृक्षाः सन्ति। तत्र पूर्वदिशायां सूर्यः उदेति। अत्र जलमध्ये एका नौका अपि विहरति। प्रश्नसङ्ख्या 4। पाठे विद्यमानानां नमः युक्तशब्दानां सङ्ग्रहं कृत्वा लिखन्तु।
यथा एकम् उदाहरणं प्रदत्तमस्ति मित्राय नमः। क रिक्तस्थानं, ख रिक्तस्थानं, ग रिक्तस्थानं, घ रिक्तस्थानं, ङ रिक्तस्थानं, च रिक्तस्थानं, छ रिक्तस्थानं, ज रिक्तस्थानं, झ रिक्तस्थानं, य रिक्तस्थानं, ट रिक्तस्थानं। प्रश्न संख्या 5। उदाहरणानुसारं कोष्ठकात् पदानि स्वीकृत्य वाक्यानि रचयन्तु। मञ्जूषायां पदानि लिखितानि सन्ति। अग्निः, आचार्या, त्रिवर्णध्वजः, जनकः, वृक्षः, देवी, भगिनी, मातामही, जननी, पृथ्वी, नदी। यथा उदाहरणं प्रदत्तमस्ति अग्नि इति शब्दमादाय अग्नये नमः इत्येवम् आत्मना रिक्तस्थानेषु लिखन्तु। क रिक्तस्थानं, ख रिक्तस्थानं। पृष्ठसङ्ख्या 35। ग रिक्तस्थानं, घ रिक्तस्थानं, ङ रिक्तस्थानं, च रिक्तस्थानं, छ रिक्तस्थानं, ज रिक्तस्थानं, झ रिक्तस्थानं, य रिक्तस्थानं। रिक्तस्थानेषु उत्तराणि लिखन्तु। अत्र पृष्ठे एकं चित्रमस्ति। चित्रे पर्वताः सन्ति, अग्रभागे वृक्षाः सन्ति, पर्वतात् एका नदी वहति। रिपीट, पर्वतात् एका नदी निस्सरति। पूर्वदिशि च सूर्यः प्रकाशमानः अस्ति। अत्र इदम् अवधेयं दानार्थे दा धातोः तथा च यच्छ धातोः योगे चतुर्थी विभक्तेः प्रयोगः भवति। यथा शिक्षकः छात्राय पुस्तकं ददाति, शिक्षकः छात्राय पुस्तकं यच्छति। प्रश्न संख्या 6। कोष्ठके विद्यमानानां शब्दानां चतुर्थी विभक्तेः रूपाणि प्रयुज्य वाक्यानि पुनः लिखन्तु। यथा एकम् उदाहरणं प्रदत्तमस्ति सैनिकः कोष्ठके देश जीवनं प्रयच्छति। अत्र रिक्तस्थाने लिखितमस्ति सैनिकः देशाय जीवनं प्रयच्छति। क माता कोष्ठके याचक वस्त्रं ददाति। रिक्तस्थानं। ख पौत्रः पितामही कोष्ठके औषधं ददाति। रिक्तस्थानं। ग अहं कोष्ठके भगिनी उपायनं ददामि। रिक्तस्थानं। घ पिता कोष्ठके सेविका इति पदं वेतनं ददाति। रिक्तस्थानं। ङ त्वं कोष्ठके मित्र पुष्पं ददासि। रिक्तस्थानं। च देवः कोष्ठके भक्त आशीर्वादं ददाति। रिक्तस्थानं। छ आरक्षकः कोष्ठके चोर दण्डं ददाति। रिक्तस्थानं। रिक्तस्थानेषु उत्तराणि लिखन्तु। चतुर्थी विभक्तं कोष्ठक प्रदत्त शब्दैः सह योजयन्तु। पृष्ठ संख्या 37। प्रश्न संख्या 7। उदाहरणानुसारं माता कस्मै अथवा कस्यै धनं ददाति इति कोष्ठके विद्यमानानि पदानि उपयुज्य लिखन्तु। अत्र एकं रेखाचित्रमस्ति। गोलाकारे लिखितमस्ति वामतः माता, दक्षिणतः गोलाकारे लिखितमस्ति ददाति इति क्रियापदं। मध्यभागे पदानि सन्ति मञ्जूषायां पुत्री, पुत्रः, पाचिका, आपणिकः, याचकः, पितामही। माता इति कर्तृपदमादाय ददाति इति क्रियापदमादाय अन्यैः शब्दैः सह चतुर्थी विभक्तिकं प्रयोगं कृत्वा निश्चैः लिखन्तु। यथा एकम् उदाहरणं दत्तमस्ति क माता पुत्री इति चतुर्थी विभक्तिकं पदमस्ति पुत्र्यै। माता पुत्र्यै धनं ददाति। ख रिक्तस्थानं, ग रिक्तस्थानं, घ रिक्तस्थानं, ङ रिक्तस्थानं, च रिक्तस्थानं। रिक्तस्थानेषु वाक्यानि लिखन्तु। प्रश्न संख्या 8। उदाहरणानुसारं रिक्तस्थानानि पूरयन्तु। यथा गणेश गणेशाय, गणेशाभ्यां, गणेशेभ्यः इति उदाहरणं प्रदत्तमस्ति।
अन्यान् आत्मना लिखन्तु। क भक्त भक्ताय रिक्तस्थानं भक्तेभ्यः। ख सेविका रिक्तस्थानं सेविकाभ्यां रिक्तस्थानं। ग अनुजा अनुजायै रिक्तस्थानं रिक्तस्थानं। घ गृहिणी रिक्तस्थानं गृहिणीभ्यां रिक्तस्थानं। ङ कुमारी कुमार्यै कुमारीभ्यां रिक्तस्थानं। च वन वनाय रिक्तस्थानं रिक्तस्थानं। छ मित्र रिक्तस्थानं रिक्तस्थानं मित्रेभ्यः। रिक्तस्थानेषु उचित विभक्तिकं पदं लिखन्तु। पृष्ठसङ्ख्या 37। योग्यताविस्तरः। 1. विश्वयोगदिवसः। जगति सर्वे जनाः जून् मासस्य 21तमं दिनाङ्कं विश्वयोगदिवसरूपेण आचरन्ति। 2. योगसूत्रम्। अस्य प्रणेता महर्षिः पतञ्जलिः अस्ति। अस्मिन् ग्रन्थे 96 सूत्राणि सन्ति। शरीरस्य मनसः च स्वास्थ्यसम्बद्धाः विषयाः अत्र विद्यन्ते। 3. हठयोगप्रदीपिका। एषः ग्रन्थः स्वात्मराम स्वामिना विरचितः। अस्मिन् ग्रन्थे विविधानाम् आसनानां विवरणं लभ्यते। तेषु कानिचन आसनानि अधः प्रदर्शितानि यथा। अत्र कानिचन चित्राणि सन्ति। प्रथमं चित्रमस्ति बालिका वज्रासने उपविष्टा अस्ति। जानुभ्यां वर्तनं कृत्वा सा उपविष्टा अस्ति। प्रथममस्ति वज्रासनं। द्वितीयं पद्मासनस्य चित्रमस्ति। एकः बालकः आसन्दे उपविष्टः अस्ति। सः 2 पादौ जानुभ्याम् अर्धं वर्तयति। पार्ष्णिद्वयं च अन्तःभागे स्तः। नेत्रद्वयं च पिधानं करोति। तृतीयचित्रे एका बालिका पादौ प्रसार्य उपविष्टा अस्ति। मुखम् अधोभागे स्थापयति। जानुं मुखेन स्पर्शति। कूर्चिकाद्वयेन च पादयोः अङ्गुल्यः स्पर्शति इति पश्चिमोत्तानासनम्। चतुर्थे चित्रे एका बालिका आसन्दे स्थिता अस्ति। तस्याः पार्ष्णिद्वयम् उपरि अस्ति। सा हस्तौ आकाशं प्रति प्रसारयति परस्परं च मेलयति इति ताडासनस्य चित्रमस्ति। अन्तिमं चित्रमस्ति हलासनस्य। अत्र एकः बालकः कटिभागम् उत्थाप्य अर्धं नितम्बेन एकः बालकः कटिभागम् उत्थाप्य नितम्बेन अर्धं वर्तयित्वा पादौ प्रसारयति। पार्ष्णिद्वयं च आकाशे अस्ति। सः स्वपादौ प्रति पश्यति। पृष्ठसङ्ख्या 38। उच्चैः पठन्तु अवगच्छन्तु च। दा धातुः परस्मैपदं लट्लकारः। एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः ददाति दत्तः ददति। मध्यमपुरुषः ददासि दत्तः दत्थ। उत्तमपुरुषः ददामि दद्वः दद्मः। दा धातुः परस्मैपदं लोट्लकारः। एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुषः ददातु दत्तां ददतु। मध्यमपुरुषः देहि दत्तं दत्त। उत्तमपुरुषः ददानि ददाव ददाम। परियोजनाकार्यम्। 1. सूर्यनमस्कारस्य 12 आसनानां भित्तिपत्राणि रचयन्तु। मन्त्रान् अपि लिखन्तु। 2. प्रतिदिनं सकुटुम्बं सूर्यनमस्कारस्य अभ्यासं कुर्वन्तु। 3. विद्याविवादाय धनं मदाय शक्तिः परेषां परपीडनाय खलस्य साधोर्विपरीतमेतत् ज्ञानाय दानाय च रक्षणाय। अस्मिन् श्लोके विद्यमानानि चतुर्थीविभक्त्यन्तरूपाणि चित्वा लिखन्तु। इति तृतीयः पाठः समाप्तः।
सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं, ध्वन्याङ्कनं वीरेन्द्र रावत, वाचनस्वरः डॉक्टर चंचल झा, निर्माण सहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली, भारतम्।